శ్రీ సుబ్రహ్మణ్య కరావలంబ స్తోత్రం వినిపిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి. హే స్వామినాథ కరుణాకర దీన బంధో శ్రీ పార్వతీశ ముఖ పంకజ పద్మ బంధో శ్రీశాదిదేవ గణ పూజిత పాద పద్మ వల్లీశనాథ మమ దేహి करावलम्बं देवादिदेवनुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीतकीर्ते वल्लीशनाथ मम देहि करावलम्बम् नित्यान्नदान निरताखिललोकरोगहारिं तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणव वाच्य निजस्वरूप वल्लीशनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल पाशादिशस्त्र परिमण्डित दिव्यपाणे श्रीकुण्डलीशधर तुण्ड शिलीन्द्रवाह वल्लीशनाथ मम देहि करावलम्बम् देवादिदेव रथमण्डल मध्यवेद्य देवेन्द्रपीठनगरं दृढचापहस्तम् सूरं निहत्य सुरकोटिभिरीड्यमान वल्लीशनाथ मम देहि करावलम्बम् हीरादिरत्नमणियुक्तकिरीटहार केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामर बृन्दवन्द्या वल्लीशनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुखैः मुनीन्द्रैः पट्टाभिषिक्तहरियुक्त परासनाथ वल्लीशनाथ मम देहि करावलम्बम् श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् सिक्त्वा तु मामवकलाधर कान्तिकान्त्या वल्लीशनाथ मम देहि करावलम्बम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्याष्टकमिदं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेव नश्यति इति श्री सुब्रह्मण्य करावलम्ब।